प्रणमामि महोदयः। प्रणमामि महोदयः। नमः। तो है ही नहीं। राकेश पाठक महोदयः, भवतः किम् अस्ति अत्र? स्क्रीन् शेर् इति भवति, उपरि अस्ति, तत्र लिखितं स्टॉप इति, तत्र टच करोतु। स्टॉप प्रेजेंटिंग मध्ये टच करोतु। कः अस्ति भो राकेश पाठकः? महोदय, विनोह विश्वविद्यालयतः एते मम अग्रजः सन्ति इति। अद्य अत्र प्रथमवारं महोदयः अस्ति। वही समस्या। अधुनापर्यन्तं जनाः न आगताः सन्ति। आम्, अद्य तु न आगतवन्तः। राकेश पाठक महोदय, स्क्रीन् शेर् न कुर्वन्तु। स्क्रीन् शेर् किं कथ्यते? स्क्रीन् शेर् इति किं प्रेषणं कथ्यते? सतः प्रेषणं वा किम् इति? चित्र प्रेषणं। तेन किं फेसबुक मध्ये अथवा यूट्यूब मध्ये आगच्छति किम्? नमो नमः महोदय। नमः। स्क्रीन् शेर् माध्यमेन यदि कोऽपि दर्शितुम् इच्छति, कोऽपि पावर् पायिण्ट् माध्यमेन, तस्य व्यवस्था अस्ति, परम् अहम् अपि सम्यक् रूपेण न जानामि कथं भवति। महोदय नमो नमः। विषयाः सन्ति यान् वयं न जानीमः। नमो नमः। नमः। जब अहं हिंदी मध्ये यत् वेबिनार् प्रचलति तं परित्यज्य आगतः। महोदय, अद्य तु अत्र वर्गः आसीत् न? यः मम आसीत् तत्र
दीदी महोदय कौन बीमारी पकड़ कर अद्य तु प्रचलति तत्र अधुना अपि चलति परन्तु अहं उक्तवान् आसम् यत् अद्य अत्र भविष्यामि अत एव परित्यज्य अत्र आगतः अधुना पर्यन्तं मधुलिका महोदया नागता अस्ति भवतु आरम्भं करोतु आं महोदय अस्मिन् 10 रूपकस्य रहस्योद्घाटनवर्गे भवतां सर्वेषां संस्कृतानुरागिणां ज्येष्ठानां गुरूणां श्रेष्ठानां च नमस्कारः सर्वेभ्यः नमो नमः अद्यतनं मङ्गलाचरणम् अहं स्वयमेव करिष्यामि करोतु आम् नमामि शमीशाननिर्वाणरूपं विभुं व्यापकं ब्रह्मवेदस्वरूपं निजं निर्गुणं निर्विकल्पं निरीहं चिदाकाशमाकाशवासं भजेऽहम् निराकारमोङ्कारमूलं तुरीयं गिराज्ञानगोतीतमीशं गिरीशं करालं महाकालकालं कृपालं गुणागारसंसारपारं नतोऽहम् प्रचण्डं प्रकृष्टं प्रगल्भं परेशम् अखण्डम् अजं भानुकोटिप्रकाशम् त्रयः शूलनिर्मूलनं शूलपाणिं भजेऽहं भवानीपतिं भावगम्यम् न जानामि योगं जपं नैव पूजां नतोऽहं सदा सर्वदासु शम्भुतुभ्यं जराजन्मदुःखौघतातप्यमानं प्रभो पाहि यापन्नमामीश शम्भो प्रभो पाहि यापन्नमामीश शम्भो नमो नमः महोदय सर्वेभ्यः नमः इदानीं अस्मिन् अस्य दशरूपकस्य रहस्योद्घाटनस्य वर्गे अहम् अद्यतन व्याख्यानस्य कृते आचार्यान् महोदयान् सादरं प्रार्थयामि महोदयाः धन्यवादः शोभनं परन्तु अद्य सर्वत्रापि प्रतीयते यत् काठिन्यमस्ति नेट् मध्ये अहमपि बहुवारं प्रयत्नं कृतवान् तदा प्रातः 10 सार्धदशवादनतः मध्ये मध्ये तु ज्वाइन् अभवत् परन्तु कट् जायमानम् आसीत् हिन्दी संगोष्ठ्याः मध्ये यद्यपि रात्रिकालतः एव बहु वर्षा अस्ति निरन्तरं तथैव झञ्झावातः अपि अस्ति कथ्यते मेघाच्छन्नं हि दुर्दिनम् अत एव दुर्दिनवत् अस्ति पुनश्च अद्य अहं स्थानपरिवर्तनमपि कृतवान् अस्मि यतोहि मध्ये मध्ये विद्युत् प्रवाहः गच्छति तत्र काठिन्यं जायते अत्र तु उपरि इन्वर्टर् माध्यमेन आगच्छति यदि गच्छत्यपि तदापि भविष्यति भवतु
पूर्वमपि सूचितवान् अस्मि यत् साहित्य अकादमी पक्षतः मम एकं संकलनं काव्यानां संकलनं काव्यमिति इत्थं नास्ति यत् बृहत् भवेत् एकः श्लोकः अपि काव्यं वक्तुं शक्यते अस्माकं काव्यस्य यत् लक्षणमस्ति तत्र इत्थं नास्ति यत् यथा मेघदूतं भवेत् कुमारसम्भवं भवेत् तथा तदेव काव्यं न तन्न काव्यम् अर्थात् एकः श्लोकः अपि काव्यं भवितुमर्हति अथवा कथयतु कविता तर्हि कवितानां संकलनम् अत्र अस्ति पूर्वं कल्पवल्ली इत्यस्याः प्रथम खण्डस्य संकलनं कृतवान् आसीत् अभिराज राजेन्द्र मिश्र महोदय द्वितीयस्य भारः मधुपरी आसीत् अद्यैव तस्य द्वितीयं प्रूफ् आगतम् अस्ति पश्यन्तु बृहत् पुस्तकं भविष्यति एकस्मिन् दिवसे भारती द्विवेदी उक्तवती आसीत् यत् हाइकू किं भवति मया उक्तमासीत् कदापि प्रदर्शयिष्यामि पार्श्वे तु अस्ति अत्र परन्तु अत्रापि मया काश्चन हाइकू कविताः संकलनरूपेण दत्ताः सन्ति तर्हि पूर्वं कानिचन हाइकू कविताः श्रावयितुम् इच्छामि केन प्रकारेण तत्र किं भवति इति मया तस्मिन् दिवसे उक्तमासीत् यत् हाइकू मध्ये केवलं पङ्क्तित्रयं भवति तर्हि परन्तु पङ्क्तित्रयमपि काव्यमस्ति मया उक्तमेव यत् काव्यम् अर्थात् किमपि बृहत् भवेत् आवश्यकं नास्ति अतएव हाइकू इत्यस्य पद पङ्क्तित्रये अपि काव्यत्वं भवति तर्हि काश्चन हाइकू कविताः मया याः अत्र सङ्कलिताः सन्ति तासां किञ्चित् विवेचनं किञ्चित् श्रावणं कर्तुम् इच्छामि अत्र अस्ति मया सम्प्रत्येव एकः अस्ति तस्य कविः कः अस्ति सः अस्ति विन्ध्येश्वरी प्रसाद मिश्रा एषः BHU मध्ये प्राध्यापकः अस्ति उत्तर प्रदेशस्यैव हमीरपुर मध्यस्थः एषः अस्ति तस्य काश्चन हाइकू कविताः सन्ति काश्चन न तिस्रः एव सन्ति प्रथमा कविता अस्ति पश्यतु पुनः गतम् अतएव ततः स्थान परिवर्तनं मया कृतमासीत् अस्तु अत्र प्रथमा कविता या अस्ति सा साम्प्रतिकी अस्ति तत्र अस्ति बहु सम्यक् रूपेण श्रवणं करणीयम् मेघ मेदुरम् वीक्ष्याकस्मात् गगनम् प्रथमा पंक्ति अस्ति मेघ मेदुरम् द्वितीया अस्ति वीक्ष्याकस्मात् गगनम् तृतीया पंक्ति अस्ति नृत्यति चेता अर्थात तृतीयायां पंक्तौ गत्वा विषयस्य स्पष्टीकरणं जायते पंक्तिद्वये अस्ति मेघ मेदुरम् वीक्ष्य
पश्य अकस्मात् गगनं, सम्प्रति गगनं दृष्ट्वा नृत्यति यतः। तर्हि एषा हाइकु। द्वितीयं तव वदनं, प्रथम पंक्ति, निर्जित मदनं मे, तृतीयायां पंक्तौ सुख सदनम, तव वदनम निर्जित मदनम, मदनम कामदेवम मे सुख सदनम। तृतीया कविता अस्ति मनो मे पश्य सर्वदा सुखमयम जीवनम कस्य, मनो मे पश्य सर्वदा सुखमयम जीवनम कस्य। इत्थं तीसरा हाइकु कविता विद्येश्वरी प्रसाद मिश्रस्य सन्ति। सम्प्रति काश्चन अन्याः हाइकु कविताः पश्यामि। अत्र अस्ति हाइकु दशकम् इति। एषः सम्भवतः वनमाली विश्वालः अस्ति, तत्र इलाहाबाद मध्ये, अधुना तु प्रयागराज अस्ति, तत्र सर गंगानाथ झा रिसर्च इंस्टीट्यूट अस्ति, तत्रैव एषः अध्यापकः अस्ति, तस्यैव तस्यैव अस्ति। सः हाइकु दशकम्, 10 हाइकु कविता अस्ति। सुखम अति श्वा, सुखम अति श्वा, श्वा अर्थात श्वाना कुक्कुरा, सुखम अति श्वा क्षुधितो निवर्तते, तृतीयायां पंक्तौ अस्ति भिक्षुको द्वारात्। ये धनिकाः भवन्ति तेषां गृहे कुक्कुराः अपि सोफासीनाः भूत्वा बहु विशिष्टं खादन्ति, परन्तु तेषां द्वारे भिक्षुकाः यदि आगच्छन्ति तेऽपि किञ्चिदपि न प्राप्नुवन्ति। सुखमत्ति श्वा क्षुधितो निवर्तते भिक्षुको द्वारा। अत्र हम केन प्रकारेण प्रूफ रीडिंग करणीयम् इत्यस्य दर्शनं कर्तुं शक्यते। अत्र मुद्रितम् आसीत् द्वारात्, भविष्यति द्वारात्, अतः एव मया कट् कृत्वा सम्यक् कृतमस्ति। पुनश्च अग्रे अस्ति द्वितीया हाइकु पत्नी स्वैरिणी कुलट, पुत्रश्च द्यूतासक्त। अत्र द्यूतासक्त इति तेन कृतमासीत्, भिन्न भिन्न रूपेण कृत्वा, अतः एव मया लिखितमस्ति WF अर्थात रॉन्ग फॉन्ट, फॉन्ट मध्ये उचितता नास्ति। तर्हि अस्ति पत्नी स्वैरिणी पुत्रश्च द्यूतासक्त। तृतीयायां पंक्तौ अस्ति जीवन मरणम्, तदा
तस्य जीवनं कीदृशं जीवन मरणं तर्हि इत्थं तृतीयायां पङ्क्तौ गत्वा भेदः कः अस्ति तस्य ज्ञानं भवति। तृतीया हैकु अस्ति अदृश्या लक्ष्मी दृश्यते सरस्वती अदृश्या लक्ष्मी दृश्यते सरस्वती यस्य निवासे। ये विद्वांसः भवन्ति तेषां गृहे किं भवति अदृश्या लक्ष्मी लक्ष्म्याः बहु महत्त्वं न भवति। दृश्यते सरस्वती सर्वत्रापि पुस्तकानि मिलिष्यन्ति यस्य निवासे। चतुर्थी हाइकु अस्ति प्राप्ते यौवने दूरं याति स्वपित्रोः मन्मथ हतः कामदेवेन हतः। प्राप्ते यौवने दूरं याति स्वपित्रोः माता पितरौ परित्यज्य मन्मथ हतः। पंचमी अस्ति स्वयं न भुक्त्वा भोजयित्वा पत्यानि पितरौ जातौ। स्वयं न भुक्त्वा भोजयित्वा पत्यानि अपत्यानि भोजयित्वा परन्तु स्वयं न भोजनं कृतं तर्हि तयोः चित्रणं किं पितरौ जातौ। एतौ तु पितरौ एव करिष्यतः। इत्थम् अग्रे अस्ति पत्नी रुष्टाय भाति प्रतिवेशिनी अर्धजरति। अर्धजरति न्यायः अस्ति तद्विषये सम्यक् रूपेण अहमपि अधुना न स्मरामि त्यजतु। अग्रिमा अस्ति प्रेमिका क्रोधः वरं पत्न्या प्रसादात् शृणुतां मित्र। प्रेमिका क्रोधः वरं पत्न्या प्रसादात् शृणुतां मित्र। अग्रे अस्ति अष्टमी म्लाना स्वकीया पत्नी म्लाना स्फुरति वामनेत्रं परकीयाया। स्वकीय पत्नी म्लाना जाता वामनेत्रं कस्या स्फुरति परकीयाया। श्रृंगार रस अस्ति। अग्रे अस्ति अहो दारिद्र्यम् आर्द्रं च तदुपरि गोधूमचूर्णम्। इदं तु बहु प्रसिद्धम् अस्ति। दरिद्रता में आटा गील बहु अल्प मात्रायां गोधूम चूर्णम् अस्ति। रोटिका निर्माणे या गृहिणी अस्ति सा संलग्ना परन्तु किम् अभवत् जलम् अधिकं पतितम्। तस्यैव वर्णनम् अत्र अहो दारिद्र्यम् आर्द्रं च तदुपरि गोधूमचूर्णम्। अग्रे अस्ति अन्तिमा हाइकु स्वं पुं भक्तेभ्यः क्रुध्यति योगी वरः। स्व पुं भक्तेभ्यः पुरुष भक्ताः ये सन्ति तान् प्रति योगी
योगीश्वरः कोऽपि यथा एषः अस्ति यः बहु वर्षेभ्यः कारागारे अस्ति, तर्हि स्वभक्तेभ्यः क्रुध्यति योगीवरः स्मेरते शिष्यान्। इत्थम् एतानि ऐकु सन्ति। तर्हि ऐकु भवती पृष्टवती आसीत्। इत्थम् इदं मम अधुना अन्तिम प्रूफ् रूपेण आगतमस्ति। अधुना पश्यामि, प्रायः एकमासानां समयः तु लगिष्यत्येव। बृहत् अस्ति। बहु धन्यवादः महोदय। अन्तिमे पङ्क्त्यां वैशिष्ट्यं भवति न महोदय? अन्तिमे पङ्क्त्यां वैशिष्ट्यम् अधिकं भवति। तृतीय अन्तिमे नहि, तत्रैव तत्रैव अस्ति। परन्तु चिन्तयतु यत् केवलं पङ्क्तित्रये एव, पङ्क्त्याः अपि बहु लघु लघु, परन्तु केन प्रकारेण तत्र किञ्चित् वैशिष्ट्यम् आगच्छति। तर्हि एषा कविता जापानी कविता कथ्यते। भाषायामपि अधुना विशेषताः सन्ति महोदय। हिंदी भाषायामपि अहं दृष्टवती लघु लघु कथा संबंधी कथा अक्सर प्रायः प्रकाशितं भवति वार्तां पत्रे। लघुकथा अति लघु, प्रायः 35 अथवा 40 वर्षपूर्वम् अत्र लघुकथा दृष्ट्या एकः कार्यक्रमः हिंदी विभागे एव जातः आसीत्। तस्य संयोजकः आसीत् मम सहपाठी मित्रं, यः अधुना दिवंगतः बालेन्दु शेखर तिवारी महोदय। सः कृतवान् आसीत्, परन्तु मह्यम् उक्तवान् यत् भवान् एव अस्य सञ्चालनं करोतु। अहं स्मरामि यत् प्रायः 4.5 घण्टात्मकम् एषः कार्यक्रमः 4.5 घण्टात्मकम् आसीत्। तस्य सञ्चालनं मया कृतम् आसीत्। तर्हि केन प्रकारेण कथं कुत्र विदेशेष्वपि अन्यभाषास्वपि लघुकथा लिख्यन्ते। अहमपि सन्नद्धो भूत्वा बहूनां कथानां संकलनं कृतवान् आसम्। यतोहि यदि कोऽपि कथा कथयति तदनन्तरं पुनश्च संयोजकस्य किं कार्यं भवति, किञ्चित् पूर्वमपि वदेत्, किञ्चित् अग्रे अपि वदेत्। तर्हि बहु श्रमेण सः कार्यक्रमः मया निष्पादितः आसीत्। तर्हि एका पत्रिका अपि तस्मिन् समये प्रकाशिता आसीत्। कुत्रापि यदि अन्वेषणं करिष्यामि सा पत्रिका मिलिष्यति। तत्र बह्व्यः लघुकथाः सन्ति। इत्थं जनाः बहु प्रकारेण किं कथयामि प्रयोगं कृतवन्तः सन्ति। एते तु प्रयोगाः एव सन्ति। तथैव दृश्यकाव्येपि बहवः प्रयोगाः सन्ति। अत्रापि यथा वयं पश्यामः 10 रूपके अपि वयं किं पश्यामः, यद्यपि अत्र रूपकानां विवेचनम् अस्ति, अतएव
दश रूपकानि यानि सन्ति तेषां विवेचनमस्ति, परन्तु 10 रूपकेष्वपि केन प्रकारेण तेषां भेदाः अपि कथिताः सन्ति। पुनश्च इत्थमेव 18 उपरूपकानि भवन्ति, परन्तु केवलम् 18 उपरूपकानि न भवन्ति, बहूनि उपरूपकानि भवन्ति। पुनश्च उपरूपकयोः अपि मिश्रणेन भिन्न भिन्न रूपेण रूपकानि आगच्छन्ति। पुनश्च नाटिका, प्रकरणिका एतेषां रूपकेष्वपि नास्ति, रूपकेष्वपि नास्ति, परन्तु नाटिका अपि भवति, यथा अस्माभिः दृष्टमेव तथैव प्रकरणिका अपि भवति। किञ्चित् वक्तुमिच्छति। त्रोटकपि श्रीगदितपि सम्भवतः। नहीं, तत्तु श्रीगदितं त्रोटकम् इत्यादिकस्य तु विवेचनम् अस्ति, परन्तु अहं कथयामि यत् 10 रूपकेषु 18 उपरूपकेषु मध्ये नाटिकायाः उल्लेखः नास्ति, तत्र प्रकरणिकायाः उल्लेखः नास्ति, परन्तु तत्र भवति। इत्थमेव षट्टकस्य उल्लेखः नास्ति, भवतु षट्टकं तु अनेन राजशेखरेण लिखितमस्ति, तत् पूर्णतया प्राकृतभाषायाम् अस्ति, परन्तु अस्माभिः तु संस्कृतस्यैव चर्चा क्रियते न। परन्तु संस्कृतस्य नाटकेषु अपि स्त्रीपात्राणि अथवा अधमपात्राणि प्राकृतभाषायाः प्रयोगं कुर्वन्ति। तर्हि एषः राजशेखरः यः अस्ति सः किं कृतवान् अस्ति, तेन एकः प्रयोगः कृतः। नाटिका भवति संस्कृतमाध्यमेन, परन्तु अनेन किं कृतं, नाटिकावदेव एकं भिन्नं रूपकं निर्मितं, यत् रूपकं प्राकृतभाषायाम् अस्ति। तर्हि तेन तस्य नाम दत्तं षट्टकम्। इत्थम् अहं कथयामि यत् भिन्न भिन्न रीत्या कवयः काव्यं कृतवन्तः सन्ति, अतएव काव्यस्य भेद निरूपणं यदि वयं करिष्यामः अपि तत्र स्थूलतया भेदाः भविष्यन्ति। अत्रापि वयं यत् पठामः तत्र स्थूलता एव अस्ति, सूक्ष्मतया यदि विवेचनं कुर्मः तर्हि बहवः भेदाः भवितुमर्हन्ति। इत्थं वैशिष्ट्यमस्ति काव्ये। मम मित्राणि कथयन्ति स्म यत् यदा कदापि भवान् दुःखी भवति तदा किं करोति। अहं कथयामि स्म कि तस्मिन् समये किमपि काव्यं नीत्वा पठामि, तेन मनोरञ्जनं जायते। परन्तु यदि भवान् अर्थशास्त्रस्य अस्ति, राजनीतिशास्त्रस्य अस्ति, यदि स्वस्य पुस्तकं पठिष्यति तर्हि किं भविष्यति। शिरसि या पीडा अस्ति सा अधिका वर्धिता भविष्यति। परन्तु अस्माकं काव्ये इत्थं वैशिष्ट्यमस्ति यत् तेन शिरोवेदना समाप्ता जायते। अतएव अस्माकं साहित्यस्य वयं छात्राः ये स्मः तेषां कृते अयं हर्षस्य विषयः अस्ति। अस्तु, अधुना तु भिन्नः एव विषयः आगतः आसीत्। पुनः केचन विषयाः वक्तव्याः सन्ति, मित्राः सन्ति। अधुनापि यदा वार्ता भिन्ना एव जाता अस्ति, पुनश्च जनानामपि एवमेव अहं तानका विषये अपि श्रुतवती महोदय।
जापनीस् पोएम् पञ्च पङ्क्तयः सन्ति तत्र तानका ध्वनि नागच्छति किं नामधेयं काव्यं? तानका तानका पञ्चपङ्क्तीनां काव्यं किमस्ति? किं नामधेयं? काव्यं न जानामि परन्तु जापनीस् पोएम् हाइकु यथा भवति तथैव तानका अपि नहीं। एकं भवति अच्छा, भवतु, ध्वनि नागच्छति भविष्यति। सम्यक् रूपेण नहीं, अस्माकं वेदेषु तु सप्त छन्दांसि सन्ति, परन्तु सप्त छन्दांसि तु स्थूलतया सन्ति, तथापि तत्र बहु अस्ति। तथैव छन्दांसि बहूनि भवन्ति। तर्हि इत्थं काव्यानां विषये अस्ति। अहं किञ्चित् भिन्नं वक्तुम् इच्छामि। सम्प्रति अहं 24तः 26 पर्यन्तं 24 तालिकातः 26 तालिका पर्यन्तम् अन्यत्र व्यस्तः भविष्यामि। 24 26 च पटना विश्वविद्यालये PhD कोर्स् इत्यस्य तत्र ते कृतवन्तः सन्ति। अस्मिन् वर्षे ऑनलाइन मध्ये न भविष्यति। पुनश्च ते किं कृतवन्तः यत् मानविकी संकायस्य एकत्र, अर्थात सर्वे यथा अस्माभिः क्रियते PhD कोर्स् मध्ये यत् संस्कृतस्य अस्ति तर्हि संस्कृतस्य एव केवलं छात्राः भवन्ति, परन्तु ते कृतवन्तः सन्ति यत् न, सर्वेषां कृते मेथडोलॉजी तु सम्यक् एव अस्ति, एकमेव अस्ति। अतएव तद्दृष्ट्या मानविकी संकायस्य यावन्तः छात्राः भविष्यन्ति सर्वेषां कृते पाठ्यं समानं भवेत्। तर्हि तत्र चतुर्विंशतितः षड्विंशतिपर्यन्तं तु नैव भवेत्। महोदय ध्वनिः न आयाति इदानीं। ध्वनिः नायाति? आम्, इदानीं आयाति। काठिन्यम् आम् आम् आं महोदय। अद्य किञ्चित् काठिन्यम् अस्ति। वृष्टि बहु अस्ति। तत्र हिन्दी वृष्टि बहु अस्ति। मध्ये मध्ये कट् जायते। तत्रापि बहुवारम् अहं संयुक्तः आसम्, पुनः वारं वारं कट् जायते स्म। अधुना एकस्य बहु महत्वपूर्णस्य विदुषः व्याख्यानम् आसीत् चौठीराम यादवस्य, तं श्रोतुम् इच्छामि स्म। विभागाध्यक्षः उक्तवान् अपि यत् महोदय अधुना तस्य व्याख्यानं प्रचलति, परन्तु मया प्रयत्नः कृतः, साफल्यं नाप्तम्। अतएव काठिन्यं जायते अद्य। भवतु, तर्हि यदि ताराकान्त शुक्लः स्वीकरिष्यति तर्हि 24-25 दिनाङ्कयोः मध्ये सः करिष्यति। पुनश्च एषः एकः विषयः। अन्यः विषयः अस्ति यत् अधुना वयं दशरूपकस्य अन्तिमे प्रकाशे स्मः। अहं चिन्तयामि यत्
चत्वारि अथवा 5 दिनानि भविष्यन्ति, अस्य समापनं भविष्यति, दिनत्रये अपि भवितुम् अर्हति। तर्हि अनन्तरं किं करणीयम्, एषः अपि विषयः अधुना स्वीकरणीयः। दशरूपकानन्तरं किम्? कोऽपि स्वमतं दद्यात्। सांख्यकारिका भवेत्। सांख्यकारिका भवेत्। आं महोदय, बहु उत्तमः विषयः अस्ति। भारती महोदय। आं महोदय, सम्यक् सम्यक् भवति। सम्यक् अस्ति। सम्यक् अस्ति। सर्वेषां मनसि यदि अस्ति तदा सांख्यकारिका भवितुम् अर्हति, यतोहि सांख्यकारिका बहु उत्कृष्टा तु अस्त्येव। सांख्यकारिका भवेत्, मम मनसि आसीत् यत् सांख्यकारिका भवेत्, तर्कभाषा भवेत्, तर्कसङ्ग्रहः भवेत्, अथवा इत्थमेव, यतोहि यथा दर्शने मम मनः रमते तथा काव्यशास्त्रे च तथा मनः न रमते। अतएव पुनः दर्शन शास्त्रमेव भवेत्, तर्हि सांख्यकारिका एव भवेत्। किम्? आं महोदय। निर्णयः जातः। सांख्यकारिका एव भवेत्। प्रणमामि गुरुजी। परमानन्दः। भवान् नालन्दीया लिखितवान् अस्ति? नालन्दायाः अस्ति? किं? जी जी जी, आं नालन्दायाः अस्ति। आम् आम्। कुत्र पठितवान् अस्ति? नालन्दा महाविहारे एव पीजी कृतवान्, स्नातकोत्तरम्। अच्छा, अहं पठितवान् आसम्। अधुना विनोबा भावे विश्वविद्यालयस्य अस्ति। आम् आम्। नहीं, कदा भवान् आसीत्? अहं तु तत्र नवनालन्दा महाविहारे अहमपि अध्यापनं कृतवान् आसम्। महोदया मीना शुक्ला महोदया अपि अध्यापनं कृतवती आसीत्। अहं तस्मिन् समये भवान् आसीत्? 14-16 इति मम सत्रम् आसीत्। तस्मिन्नेव समये तु आवामपि गतवन्तः आस्ताम्। नाहं न स्मरामि। गुरुजी, न भवन्तः न गतवन्तः। अच्छा। तस्मिन् समये राजीव रंजन जी तत्र सम्पूर्णानन्द विश्वविद्यालयस्य ते आगच्छन्ति। मया स्मरणमस्ति। तर्हि तत्रैव एका संगोष्ठी अस्ति। आम्, 25 दिनाङ्के रूबी महोदया कृतवती अस्ति। अतः तत्र अहं व्यस्तः भविष्यामि, अतएव 25 एषः वर्गः न भविष्यति। गुरुजी, मम इच्छा अस्ति यत् अर्थशास्त्रमपि पठनीयं, यदि समयः मिलिष्यति तर्हि। अर्थशास्त्रमपि सम्यक् भवितुमर्हति, परन्तु सम्पूर्णम् अर्थशास्त्रं कथं भवेत्? अर्थशास्त्रं तु बृहदस्ति। भवतु, तर्हि चिन्तयामः। अर्थशास्त्रमपि भवतां इदं चिन्तितमस्ति, इदमपि बहु उत्कृष्टम् अस्ति, परन्तु अर्थशास्त्रं बहु कठिनम्। भारतस्य इतिहासस्य विषये मम जिज्ञासा अस्ति। नहि, परन्तु भारतस्य इतिहासः तत्र नास्ति। अर्थशास्त्रं तु किञ्चित् भिन्नमस्ति। तस्मिन् इतिहास केवलं राजनीति विषये अस्ति, परन्तु अहं चिन्तयामि केवलं राजनीति इत्यस्य नास्ति। अर्थशास्त्रं मया
सम्यक् रूपेण तु न कथयिष्यामि, पठितमस्ति, परन्तु पठितमस्ति। मध्ये मध्ये अपि पठामि। सर्वम् अस्ति तत्र तु। सर्वं किं सर्वम् अस्ति। अहं तु कथयामि यत् समाजशास्त्रम् अस्ति। आमां पुनश्च समाजशास्त्रातिरिक्तं नीतिशास्त्रमपि अस्ति। आम् तर्हि समाजशास्त्रे तु अर्थशास्त्रं, राजनीतिशास्त्रं, समाजशास्त्रं इदं सर्वम् आगच्छति, परन्तु तत्र एतदतिरिक्तं नीतिशास्त्रमपि अस्ति। नीतिदृष्ट्या बहवः विषयाः सन्ति तत्र, परन्तु तस्य कश्चन अंशः अहं स्वीकरिष्यामि, पश्यामि यत् केचन अंशाः तत्र ये सन्ति तेषां वाचनं भवितुमर्हति। यथा राजनीतिदृष्ट्या राजधर्मविषये पूर्वं साङ्ख्यकारिका एव पूर्वं साङ्ख्यकारिका भवेत्, पुनः अहं पश्यामि तत्र कः अंशः भवेत्। नहीं, अहं तु मॉरिशस् देशे अपि अध्यापनं करिष्यामि। अधुना तेषां सत्रं नास्ति, अत एव सेप्टेम्बर् मासस्य अन्तिमसप्ताहतः ते उक्तवन्तः सन्ति। तत्रापि तेषां पाठ्यक्रमे अर्थशास्त्रम् अस्ति। अर्थशास्त्रस्य कश्चन अंशः तत्र अस्ति। तर्हि एषः विषयः अपि स्वीकार्यः अस्ति। भवतु, अधुना तु समयः समाप्तः एव जायते। महोदयः, अहं किञ्चित् प्रष्टुमिच्छामि यत् काव्यस्य एषा हाइकु कविता इति पद्धतिः अस्ति, एषा पद्धतिः कदा प्रारब्धा अस्ति, कदातः? न अहं जानामि, एतस्मिन् विषये अहं कथं जानामि। एषा कविता या भवति हाइकु, सा तु जापान देशस्य अस्ति। ओ अस्तु। अतः एव अत्र किं कृतवन्तः सन्ति जनाः, यत् हाइकु कविता दृष्ट्वा तद्दृष्ट्या एव संस्कृतेन अपि हाइकु कविता निर्मितवन्तः सन्ति। हिंदी भाषायां दोहा चौपाई इत्यादिकं भवति। एतादृशं छन्दः अस्माकं संस्कृते नास्ति, परन्तु अधुना विद्वांसः इत्थमपि लिखितवन्तः सन्ति। दोहा चौपाई रूपेण अपि ते नूतन प्रयोगाः कृतवन्तः सन्ति। तथैव हाइकु इत्यादिकं विदेशस्य अस्ति, अतएव तेषाम् आरम्भः कदा अभवत् इति तस्मिन् विषये कथम् अहं जानीयाम्। न महोदय, अहं चिन्तयन् आसं यत् भारते एव कदापि अभवत् वा इति। नहीं। भारते यथा तत्रैव अग्रे अहं दृष्टवान्, ब्रिजेश कुमार शुक्लस्य अस्ति। ब्रिजेश कुमार शुक्लः अथवा बहवः, न केवलं सः, बहवः सोहर गीतं लिखितवन्तः सन्ति। गलज्जलिका अपि महोदय। हाँ, गलज्जलिका, फाल्गुनिक अस्ति, कजरी अस्ति, राजेंद्र मिश्रा तु सर्वत्रापि कृतवान् अस्ति। सः तु एतादृशः अस्ति यत् तस्य स्मरणे अपि बहवः सन्ति। आरात्रम् अहं तु राजेंद्र मिश्रेण श्रुतवान् अस्मि तस्य कविता। यदा कदापि इत्थं भवति स्म यत् सर्वं कार्यं परित्यज्य वयं रात्रिपर्यन्तं अकस्मात् दृष्टं यत् अरे 3 कालः सञ्जातः, तर्हि दिवाकाले तु कार्यं करणीयम् अस्ति, अत एव शयनं भवेत्। तर्हि 3 वयं शयनं प्रति गच्छामः। तथैव आसीत् जगन्नाथ पाठक महोदय।
जगन्नाथ पाठकः तु अत्रैव पलामू मध्यस्थः एव आसीत्। सः अपि तथैव तेन तु नूतन प्रयोगाः बहवः कृताः। अधुना सः नास्ति, सः सर गंगानाथ झा रिसर्च इंस्टीट्यूट मध्ये प्रधानाचार्य आसीत्। पूर्वम् अत्रैव पलामू मध्ये विद्यालये सः शिक्षकः, संस्कृत विद्यालये शिक्षकः आसीत्। ततः एव सः सेवाम् आरब्धवान्। अनन्तरं सः तत्र गतवान् आसीत्। बहूनि कार्याणि तेन कृतानि सन्ति। सः यथा मधुशाला अस्ति तथैव तेन संस्कृते निर्मितम् अस्ति। इत्थम् एते कवयः ये सन्ति ते नूतन प्रयोगान् कृतवन्तः सन्ति। तेषु सर्वोत्कृष्टः अस्ति राजेन्द्र मिश्रा। एकवारम् अहं स्मरामि, तत्र श्री राधावल्लभ त्रिपाठी महोदय सागर विश्वविद्यालये एकां संगोष्ठीम् आयोजितवान् आसीत् अर्थशास्त्रे, कौटिल्य अर्थशास्त्रे। तत्र मम निबन्धः आसीत् गुप्तचर व्यवस्था कृते। अर्थशास्त्रे कीदृशी गुप्तचर व्यवस्था अस्ति तद्विषये अहं तत्र स्वकीयं निबन्धं पठितवान् आसम् प्रायः 40 वर्षपूर्वं। तत्र किमासीत्, एकः कोऽपि शायर आसीत्। सः मध्यप्रदेश सर्वकारेण चितः आसीत् यत् सर्वोत्तमः एषः कविः अस्ति राष्ट्रभक्ति दृष्ट्या। तर्हि लॉयन्स क्लब मध्ये तस्य अलङ्करणम् आसीत्। राधावल्लभ त्रिपाठी महोदय उक्तवान् यत् ते अस्मान् अपि आह्वयन्ति। वयं सर्वे गतवन्तः सायङ्काले। तत्र आसीत् किं, तस्य श्रावणमपि अभवत्। सः शायर महोदयः किञ्चित् श्रावितवान्। मुस्लिमः आसीत्, नाम न स्मरामि। परन्तु ये आयोजकाः आसन् ते उक्तवन्तः यत् भवतां मध्ये यदि कोऽपि एतादृशः कविः स्यात् यत् भक्ति राष्ट्रभक्ति दृष्ट्या किमपि श्रावयिष्यति तर्हि आगच्छतु। तर्हि रमाकान्त शुक्लः अपि आसीत्, पद्मश्री रमाकान्त शुक्लः। तस्य भाति में भारतम इति कविता तु बहु प्रसिद्धा अस्ति। परन्तु सः उक्तवान् न, राजेन्द्र मिश्रः गच्छेत्। राजेन्द्र मिश्रः गत्वा प्रायः 45 निमेषपर्यन्तम् एकामेव कवितां श्रावितवान् राष्ट्रभक्ति दृष्ट्या। स्मरणे अपि तस्य सर्वे इत्थं मोहिताः अभवन् यत् शायर महोदय तु आगत्य आलिङ्गनं कृतवान् यत् अहं तु कुत्रापि नास्मि भवतः सम्मुखम्। तर्हि इत्थं राजेन्द्र मिश्रः बहु महत्वपूर्णः विद्वान्। अहं प्रथमवारं यदा इलाहाबाद मध्ये गतवान् आसम्, PhD, तत्र PhD कथ्यते, DPhil इति कथ्यते। तर्हि DPhil इत्यस्य मौखिकी परीक्षायां तदा सः तस्मिन् समये सः स्कूटर चालनं करोति स्म। इलाहाबाद विश्वविद्यालये सः आसीत् तस्मिन् समये। सः मह्यं रेल स्थानकतः नीत्वा गृहं प्रति नीतवान्, पुनश्च विश्वविद्यालयं नीतवान्, पुनश्च गृहं गत्वा अनन्तरं रात्रौ मम ट्रेन् यानम् आसीत्, सः प्रापितवान्। इत्थं मम सः अतीव, परन्तु सः वर्यः अस्ति, बहुवर्यः अस्ति। सः मम अग्रजतुल्यः अस्ति। तर्हि इत्थं मया अहं स्वयं कवितां न करोमि। मम मित्रम् आसीत् महेश महोदयः, यः भागलपुर विश्वविद्यालये आसीत्। तस्य प्रायः 6 मास पूर्वं
निधनं जातम् अष्टमासपूर्वं सः वारं वारं कथयति स्म अनेन प्रकारेण भवान् कवितालेखनं करोतु। एषः रामाशीष पाण्डेय मम सहपाठी अस्ति, एषः अपि वारं वारं कथयति स्म, परन्तु मम मनः कदापि नाभवत् काव्यलेखने, कवितां कदापि न कृतवान्। परन्तु अहं ह्यः एव हजारीप्रसाद द्विवेदी विषये उक्तवान् यत् सः अनेनैव मम वक्तव्यस्य आरम्भः आसीत् यत् हजारीप्रसाद द्विवेदी महोदय कारयित्री प्रतिभायाः आसीत्, भावयित्री प्रतिभायाश्च आसीत्। राजशेखरः काव्यमीमांसायां समीक्षकाः द्विविधाः भवन्ति, नहीं, विद्वांसः द्विविधाः भवन्ति, कारयित्री प्रतिभायुक्ता, भावयित्री प्रतिभायुक्ताश्च। कारयित्री प्रतिभा ये किंचित काव्य निर्माणं कुर्वन्ति, भावयित्री प्रतिभायुक्ताः ये भवन्ति ते समीक्षकाः भवन्ति, आलोचकाः भवन्ति। यथा अहमस्मि, केवलं समीक्षा जगति समीक्षां कृतवान् अस्मि, स्वतंत्र रूपेण मया काव्य निर्माणं न कृतमस्ति, परन्तु हजारीप्रसाद द्विवेदी महोदय कारयित्री प्रतिभायुक्तः अपि आसीत्, भावयित्री प्रतिभायुक्तः अपि आसीत्। अनेनैव प्रकारेण अहं ह्यः स्वकीयं विषयं स्थापितवान् आसम्। तर्हि राजेन्द्र मिश्र अस्मिन् वर्षे सः पद्मश्री सम्मानेन सम्मानितः जातः। भवतु अद्य तु केवलं गप्प जातम्। एषः हजारीप्रसाद द्विवेदी महोदयः कथयति स्म सर्वदैव यत् अहं तु सर्वदैव गप्प करोमि। सः बहु हास्यं करोति स्म। मया सः वारद्वयं श्रुतः अस्ति। गप्प माध्यमेनैव सः किं न कथयति स्म। तस्य 4 उपन्यासाः सन्ति। कोऽपि जानाति? मेघदूत एक कहानी अपि अस्ति किम्? मेघदूत एक कहानी मेघदूत कहानी अस्ति, विस्मरामि। परन्तु उपन्यासः सः नास्ति। परन्तु सः उपन्यासः नास्ति। तस्य उपन्यासेषु सन्ति बाणभट्ट की आत्मकथा, चारुचंद्र लेख, पुनर्नवा, पुनश्च अनाम दास का पोथा। अनाम दास का पोथा इत्यस्य अपरं नाम अस्ति रैक्व आख्यानम् इति। संभवतः बृहदारण्यकोपनिषदि एका कथा आगच्छति यत् रैक्व नामकः एकः ऋषिः अस्ति। तस्य पार्श्वे यथा अहं स्मरामि जानुश्रुतिः नामकः एकः राजा ज्ञान प्राप्त्यर्थं गच्छति। सः रैक्व केवलं किंचित वस्त्रं धारयति स्म, तस्य शरीरे कण्डूयनम् आसीत्, खुजली आसीत्, वारं वारं कण्डूयनं करोति स्म। तस्य जानुश्रुतेः गुरुः उक्तवान् आसीत् यत् त्वं तत्रैव गच्छतु, सः भवन्तं अध्यात्म शिक्षां शिक्षयिष्यति। एषः दृष्टवान् यदा सः उक्तवान् यत् ध्वनिः न आयाति।
प्रकारेण सः शिक्षां दत्तवान् आसीत् इति तस्य विवरणं तत्र अनामदासः कोथा इति मध्ये अस्ति। सः यथा लिखितवान् अस्ति कि उपन्यासः संस्कृतस्यैव आधारभूमौ विराजमानाः सन्ति। तत्र तस्य महोदयस्य गप्प प्रणाली या अस्ति तस्याः दर्शनं सर्वे करिष्यन्ति। भवतु महोदय, अस्य कार्यक्रमस्य एतदेव मुख्यं फलम् इति अहं चिन्तयामि। यतोहि एतद् ज्ञानं कुत्रापि न मिलिष्यति। न मिलिष्यति। मम गुरुः आसीत् हिन्दी विषयस्य प्रोफेसर केशव प्रसाद महोदयः। सः अत्रैव रांची संस्कृत महाविद्यालये यदा अहं वर्षद्वयपर्यन्तं छात्रः आसम् तत्र हिन्दी भाषायाः सः मम गुरुः आसीत्। सः उक्तवान् यत् किं त्वम् उपन्यासं पठसि अथवा न? अहं तु न उपन्यासं पठामि। अरे उपन्यासं न पठिष्यति तर्हि कथं ज्ञानं भविष्यति, भाषा कथं सम्यक् भविष्यति? हिन्दी भाषायाः कृते हिन्दी भाषायाः उपन्यासादिकं पठनीयम् इति। तदा सः किं कृतवान्, तस्मिन् समये पुस्तकालये संस्कृत महाविद्यालयस्य पुस्तकालये 8 भागेषु मानसरोवरम् अस्ति। प्रेमचन्द्रस्य कथायाः संकलनं, सर्वाः कथाः, मया सर्वाः अपि कथाः पठिताः सन्ति तस्मिन् समये। तदनन्तरं प्रायः तस्य 11-12 उपन्यासाः सन्ति। तस्मिन् समये तु न, परन्तु प्रायः सर्वेपि तस्य उपन्यासाः मया पठिताः सन्ति। यथा सम्प्रति जनाः वर्तनी इत्यत्र अशुद्धयः कुर्वन्ति। लेखने स्पेलिंग मिस्टेक इति यत् कथ्यते। परन्तु यदा अहं विद्यालयतः महाविद्यालयपर्यन्तम् आगतः तस्मिन् समये अपि अहं कदापि वर्तन्याम् अशुद्धिं न करोमि स्म। स्पेलिंग मिस्टेक हिंदी भाषायां न भवति स्म। तत्र तु कारणम् अस्माकं पितृचरणाः सन्ति, ते मम गुरवः अपि। अत एव ये वर्तन्याम् अशुद्धयः कुर्वन्ति, मम पितृचरणाः ये आसन् ते किं कारयन्ति स्म, यदि एका अशुद्धिः जायते स्म 10 वारं लिखतु, पुनः यदि अशुद्धिः जायते स्म तस्यैव शब्दस्य लेखने तदा 20 वारं लिखतु। अनेन प्रकारेण अधुना किं पश्यामि, प्रायः विविधेभ्यः विश्वविद्यालयेभ्यः, अहं जानामि 20 विश्वविद्यालयेभ्यः यदा कदा मम पार्श्वे उत्तर पुस्तिकाः आगच्छन्ति एमए कक्षायाः, तत्र किं पश्यामि, एकस्मिन्नेव पृष्ठे 10 शुद्धयः, तथापि वयमेव 60% अंकाः तान् दद्मः। एषा स्थितिः अस्ति। महोदय, ध्वनिः न आयाति इदानीं। नेटवर्क समस्या अस्ति।
आम तदेव। सर्वत्र वृष्टि जायमान अस्ति खलु। आम् आम्। शांति पाठः भवेत्। आं महोदय करोमि। किञ्चित् प्रतीक्षां कुर्मः वा? करोमि। ते सन्ति किन्तु ध्वनिः किमपि न आयाति, अतः प्रयत्नः करणीयः। भवतु न भवतु हि यदा हरि ओं महोदय, ध्वनिः न आयाति इदानीं। तेषां कट् जातं महोदय। इदानीं शान्ति पाठः करोमि वा? करोतु शांति पाठम्। अस्तु महोदय। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। सर्वेभ्यः नमो नमः। नमो नमः महोदय। नमांसि सर्वेभ्यः। नमो नमः सर्वेभ्यः।